नमस् नमस्कार मित्रांनो, मी आज तुमच्यासाठी गणपती अथर्वशीर्ष सादर करत आहे. हरि ओम. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं. श्वेतं वच्मि सत्यं वच्मि अवत्वमाम् अभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचां नमो शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्भुवातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयः त्वं चिन्मयः त्वरानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं प्रतिष्ठति, सर्वं जगदिदं त्वयमेषति. त्वं भूमिरापो निलो निलो नभः, त्वं चत्वारिमात्पराणि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चंद्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिपुरोच्चारवर्णादितरन्तरम् अनुस्वारः पुरतरः अर्धे दूर्षितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्. अकारः पूर्वरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धां संहिता संधिः सैषा गणेशविद्या गणकऋषिः नित्र गायत्री छन्दः गणपतिर्देवता. ओम गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्तं चतुरस्तं पाशमं कुशधारिणं रदं च वर्धमस्ते विग्रामं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तं लम्बार्धुरिक्ताङ्गं रक्तपुष्पैः सपूजितं भक्तां लुकम्पिनं देवं जगत्कारणमुच्चितम् अविर्भूतस्रष्ट्यादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनं वरः. नमो रातपतये नमो गणपतये नमः. प्रमथपतये अस्तु लंबोदराय एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्.